ॐ ॐ ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। अस्माकं सौभाग्यं यत् अद्य सङ्घटने नेतृत्वकौशलम् इति विषयम् अधिकृत्य अस्मान् बोधयितुं समागतः अस्ति श्रीमान् नटेश जानकीराम महोदयः। दक्षिणभारते कावेरीसमुद्रसङ्गमनिकटवर्तिनि कस्मिंश्चित् कुग्रामे प्राप्तजन्म अयं महोदयः सम्प्रति 78 वर्षीयः। महोदयस्य 2 पुत्र्यौ 4 दौहित्राः च। सिस्टम् इंजीनियरिंग विषये विद्यावारिधिपदव्या अलङ्कृतः। उपपञ्चाशाः वर्षाणि यावत् अमेरिकायां वसन् अस्ति। तेषु उपचत्वारिंशत् वर्षाणि यावत् विभागाध्यक्षोपाधिना वायुसेनासम्बन्धिवस्तुनिर्माणकार्ये $2,000 यावत् आयव्ययाधिकारदायित्वम् आसीत्। 14,200 वर्षे महोदयः लौकिकव्यवहारात् निवृत्तः अभवत्। 18 वर्षाणि यावत् संस्कृतभारत्याः कार्यकर्ता। आ13,200 वर्षात् अध्यक्षत्वेन कार्यरतः सन् सर्वान् कार्यकर्तॄन् प्रेरयति। सङ्घटनकार्यं, स्वाध्यायः, अध्यापनं च इति कालक्षेपः अस्ति महोदयस्य सम्प्रति। स्वागतं नटेश महोदय। तदा भवतां मे हृदि सद्गुरुचरणारविन्दे यस्यान्तं नादिमध्यं न किकरचरणं नामगोत्रं न सूत्रं नो जातिर्नैव वर्णा न भवति पुरुषो नो नपुंसं न च स्त्री नाकारं नो विकारं न गिजनिमरणं नास्ति पुण्यं न पापं तत्त्वन्नो तत्त्वमेकम् सहजसमरसं सद्गुरुं तं नमामि। संस्कृतिसम्प्रदाय जननी या सर्वविद्याप्रसू या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता या वेदोपनिषत्पुराणजयसत्काव्यश्रिया राजते सा भाषाद्युतसदां सदा विजयताम् आचन्द्रतरारुणम्। कैलासशिखरे मध्ये शङ्करस्य शिवालये देवाः तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु। आदरणीयाः संस्कृतबान्धवाः, नमो वाकं ब्रवीमि। अद्य सङ्घटने नेतृत्वकौशलम् इति विषयम् अधिकृत्य ईषद् यथामति विवक्षुरस्मि। यदत्र मया उच्यते तत्सर्वं
मम जीवने अनुभूतम् अभ्यस्तम् अधीतं दृष्टं श्रुतं वा न तु प्रेमबुद्धिजनितं नाम दिस् इस् नाट् generated by chat GPT आस्तां तावत् किन्तु अत्र सङ्घटने नेतृत्वकौशलम् इति शीर्षकम् अस्ति तत्र सङ्घटनम् इति किमर्थम् नेतृत्वकौशलं नेतृत्वम् इति सर्वत्र सर्वासां संस्थानां कृते युज्यते खलु सङ्घटनमिति किमर्थं तत्र उक्तं को वा भेदः इति प्रश्ने सति एवं समाधीयते आदौ सङ्घटनं नाम किम् इति ज्ञातव्यं भवन्तः सर्वे प्रायः जानीयुः सङ्घटनं नाम ज्येष्ठैः पूर्वमेव सम्यक् विशदीकृतं स्पष्टीकृतं च समानलक्ष्यमुद्दिश्य मैत्रीबन्धस्य आधारेण स्वार्थं विहाय समर्पणभावेन विशिष्टां कार्यपद्धतिम् आश्रित्य नियतं कार्यं कुर्वतां कश्चन समुदायः नाम सङ्घटनम् इति लोककल्याणार्थम् एव नियतं कार्यम् तत्र समानलक्ष्यम् अस्ति कानि सङ्घटनानि अत्र उदाहरणार्थं सेवा अन्ताराष्ट्रीयन्यासः सेवाभारती संस्कृतभारती विद्याभारती राष्ट्रीय स्वयंसेवकसङ्घः हिन्दुस्वयंसेवकसङ्घः एकलव्यनाश इत्यादि बहूनि सङ्घटनानि सन्ति तत्र संस्कृतभारतीयाः कृते समानलक्ष्यम् अस्ति समानलक्ष्यं किम् तत्र अवनितले पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा इति घोष्यते तत्र च दैनन्दिनव्यवहारे संस्कृतभाषा व्यवहारभाषा भवेत् इति मुख्यलक्षणं लक्ष्यम् अस्ति तथोपि विस्तरेण वदामः चेत् शास्त्रशिक्षणरक्षणं वेदवाङ्मयबोधनं दिव्यसंस्कृति पोषणं भव्यभारतवैभवम् इति अस्ति अनन्तरं मैत्रीभावः समर्पणचित्तं परार्थभावः विशिष्टकार्यपद्धतिः इत्यादि अत्र समुदायस्य कल्याणमुद्दिश्य वयं कार्यं कुर्मः तासु संस्थासु समानलक्ष्यं किं मैत्रीभावः अस्ति वा इत्यादीनां विचारः भवति चेत् एव तत्र भेदं वयं पश्यामः अन्यासु संस्थासु समानलक्ष्यम् अस्ति एव प्रायः सर्वत्र धनलाभः एव समानलक्ष्यं तत्र तु दोषः इति नास्ति परन्तु तेषां व्यवहारः प्रतिपादं संवत्सरे कियत् धनं प्राप्तम् इति एव अस्ति तत्र तु मैत्रीभावः इति संस्कृतभारत्याः आधारफलकम् अस्ति
तत्तु तत्र नास्ति। कथम्? अत्र हारः मानः गौरवम् इत्यादिषु स्पर्धा यत्र वर्तते तत्र पैशून्यं, कापट्यम्, औद्धत्यम् इत्यादि सर्वं व्याप्रियते। तथा हि एव के केषुचन विभागेषु, लघुविभागेषु अधस्तननियोज्यानां कृते मैत्रीभावः प्रायः भवति एव। तत्र तु परस्परस्पर्धा स्पर्धा तावती नास्ति, किन्तु सर्वत्र मैत्रीभावः इति नास्ति। अत्र बाह्यदृष्ट्या मैत्रीभावः प्रायः भवेत्, परन्तु मनः प्रविश्य पश्यामः चेत् तद् नास्ति एव। कथम् अहम् उपरि गच्छामि, यथा कथञ्चित् इति एव अस्ति, भवतु। अनन्तरं समर्पणभावः तत्तु नास्ति एव, तत्र न कार्यम्। विशिष्टकार्यपद्धतिः अस्ति वा? अस्ति एव, किन्तु विशिष्टपद्धतिं विना अत्र संस्था नश्यति एव। तदा हि नियतं कार्यं तदपि अस्ति। अत्र बह्व्यः संस्थाः सन्ति। टार्गेट् इति अस्ति, अमेज़ान् इति अस्ति, गूगल्, तत्र च धनलाभम् उद्दिश्य ते कार्यं कुर्वन्ति। लोककल्याणम् इति प्रायः परोक्षेण प्रायः भवति एव, परन्तु तत्तु न लक्ष्यम्। किन्तु काश्चन संस्थाः यद्यपि प्रदूषणं, व्याधिशमनं, विद्यालयाः इत्यादिषु लोककल्याणार्थम् इति उक्त्वा प्रवृत्ताः सन्ति, तदापि तासु संस्थासु धनलाभाकाङ्क्षा एव प्राधान्यमावहति इति वयं पश्यामः। यद्यपि धनलाभः न दर्श्यते, तथापि अत्यन्त अधिकवेतनं, प्रथमश्रेण्यां विमानेन प्रवासः, सुन्दरप्रकोष्ठाः, महागनी उत्पीठिकाः इत्येतेषु वरिष्ठकारीणां स्वलाभव्ययः क्रियते। तत्र ओवर् हेड् इति यद् उच्यते तत् अत्यन्त अधिकः अस्ति। काचन संस्थाः इति एवम् अस्माकं धनं स्वीकृत्य अन्येषां कर्मकार्यार्थं विनिमयः क्रियते इति उच्यते। तत्र तु अत्र व्यवहारव्ययः एव अत्यन्तम् अधिकम् अस्ति। तद् अवशिष्य यद् किमपि अस्ति तदेव तत्र उपयुज्यते इति अस्ति। तथा हि बहुभेदः अस्ति। सङ्घटनम् इति लौकिक अन्य संस्थाः अलम् अतिविस्तरेण अग्रे वयं गच्छामः। अस्माकम् अत्र विषयः तु सङ्घटने नेतृत्वकौशलं किम् इति। अत्र सङ्घटनस्य नेता कीदृशः? अत्र नेत्री इति अपि भाव्यम्। नेता नेत्री अत्र लिङ्गभेदः नास्ति। सः उदाहरणपुरुषः, दृष्टान्तः इव योजयितुम् अर्हः, नाम एक्साम्पलरी पर्सन्। सः समीपं पश्यति, पारदर्शी अपि। सः अग्रणीः अनुयायी च। कथम्? तत्र नेता सर्वदा अग्रणीः एव इति
वदामः खलु तद् सङ्घटनेन पश्यामः, तत्र विचारयिष्यामः। अनन्तरं संशयग्राही विमृश्यकारी, सम्भावनागुणशीलः, शीलः शीघ्राध्यायी, विशेषज्ञैः समावृतः, अभिप्रायभेदः अस्ति, तत् आत्मानं परिष्कृत्य यथोचितं कार्यं करोति। सः कार्यसाधनक्षमः, गणकार्यशीलः च, स्वभावं न्यूनतां च अवगच्छति, विश्वासयोग्यः, प्राप्तविश्वासः, अभिप्रायभेदान् ज्ञात्वा झटिति तान् निवारयति। अभिप्रायभेदे एव सर्वं तत्र आरम्भः। तेन सम्पर्कराहित्यं, विश्वासराहित्यं, मैत्रीभङ्गः, विरोधः इति भवति। तदा हि आदौ एव तस्य निवारणं भवति इति। समतां पश्यति सर्वत्र, लघुकार्यमिति नास्ति। रकः इति न चिन्तयति। ज्ञानाम् अर्हतागुणं कार्यविभाजनं च करोति सः नेता। इदानीं प्रत्येकं गुणं गुणः कः इति अत्र विचारयामः। आदौ दृष्टान्तयोग्यः, दृष्टान्तः इव योग्यः, अनुसर्तुं योग्यः, उदाहरणपुरुषः। सः किं करोति? किमपि अनुक्त्वा स्वसद् अनुष्ठानेन एव अन्यान् प्रेरयति, प्रचोदयति, प्रवर्तयति च। तस्य चित्ते वाचि क्रियायाञ्च साधूनाम् एकरूपता इत्यस्य उदाहरणपुरुषः। एतत् सर्वं सङ्घटने एव भवति, न तु अन्यत्र। सङ्घटने साह्यरूपेण सर्वत्र प्रथमः तिष्ठति। प्रातःकाले एव सर्वेषाम् आगमनात् पूर्वं सः आगच्छति, यत् अवशिष्टकार्यं करोति, सर्वान् नयति च कार्यक्रमे, आसन्दान् समीकरोति इत्यादि विषये साधारणकार्यकर्तारं मन्यते। तत्र मार्जनकर्म उदा अध्यक्षं सः समं पश्यति एव। एतत् नीचकार्यमिति नास्ति, निर्व्याजभावेन व्यवहरति। तत्र कापट्यं नास्ति, सत्यम् अस्ति चेत् सः प्राप्तविश्वासः। सः एव अनुयायिनः तं दृष्ट्वा अनुसरन्ति अथवा न अनुसरन्ति। विश्वासयोग्यः, अस्मान् न त्यजति इति विश्वासः अस्ति। प्रमादे कृते सर्वेषां पुरतः क्षमां याचते। सर्वे दोषयुक्ताः एव, नेता अपि दोषयुक्तः प्रायः कदाचित् यदृच्छया वा अन्यथा वा करोति चेत् सर्वेषां पुरतः प्रमादः, दोषः वा अपमानः क्रियते चेत् सर्वेषां मध्ये एव क्षमां याचते। अतः पृथक् कृत्वा महोदय अहं मया दोषः कृतः इति न वदति। उपाधिना दायित्वं पश्यति, न तु गौरवप्राप्तिम्। अत्र गीताचार्यः वदति, यद्यदाचरति श्रेष्ठ तत्तद् एव इतरो जनः।
सः यत् प्रमाणं कुरुते लोकस्तदनुवर्तते इति तृतीयाध्याये गीताचार्येण उक्तम्. वाट् एवर् एवर् ए ग्रेट् मैन् डस् that the other men also do. तदा एव सः उदाहरणपुरुषः. Whatever he sets up as the standard that the world, nama, mankind follows. अनन्तरम् आराध आराध च दृष्टिः इति उच्यते. आराध दृष्टिः नाम समीपस्थ दृष्टिः. आराध दृष्टिः नाम दूरस्था दृष्टिः इति अपि अर्थः. आराध इति अव्ययं तत्र सन्निकृष्टमपि विप्रकृष्टमपि तत् एवं विनोदार्थं तत्र उक्तं. सः समीपं पश्यति, आगामिनि वर्षे वा द्वित्रिषु वर्षेषु किम् इति पश्यति. पारदर्शीत पारं पश्यति नाम टैक्टिकल थिंकर, स्ट्रेटेजिक थिंकर. घटने केचन नेतारः समीपमेव पश्यन्ति, न तु पारदर्शिनः, न स्वप्नदर्शिनः. ते 5 वर्षेषु 10 वर्षेषु अन्ये 20 वर्षेषु किम् इति न पश्यन्ति. तत्र दोषः तु नास्ति, परन्तु तेषां गुणवत्ता टैक्टिकल इति अस्ति. परन्तु स्ट्रेटेजिक पारदर्शिनः अपि भवेयुः. यस्मिन् उभावपि प्रदर्श्यते सः उत्तम नेता. नेतारः स्वप्नदर्शिनः, न स्वप्नं पश्यति चेत् केवलं स्वप्नः एव, परन्तु तद् कदा सर्वदा मनसि अस्ति. तद् किमर्थं तद् साधयितुं शक्नोमि इति चिन्तयति. तदर्थं तस्य प्रयासः भवति, अन्यान् प्रेरयति, प्रायः साधयति च. सा हि आराध च दृष्टिः इति तस्य गुणवत्ता. अपि च सः अग्रणीः अनुयायी च एव. कथम् अग्रणीः कथम् अनुयायी च. प्रबन्धकः नेता सर्वे जनरल सर्वे सर्वेषां पुरतः एव अस्ति खलु, नयति इति न तु. अत्र एव अत्र वैशिष्ट्यम् अस्ति. कदा सः अग्रणीः, कदा सः अनुयायी. किमर्थं सः अनुयायी भवति इति अत्र वैशिष्ट्यम्. अग्रणीः यदा पन्थाः खिलीभूतः दुस्तरः तदा सः अग्रणीः अनुभवी नेता. सः स्वानुभवेन संशयं गृह्णाति, अन्यान् नयति. सः अग्रेसरः. यदा पन्थाः सरलः अस्ति तदा सः अन्यान् प्रेरयित्वा अग्रे संस्थाप्य प्रशिक्षणेन अन्यथा वा
नेतृत्वकौशलं प्रापयति। तथा हि तु एकस्मिन् अवसरे एकः एव नेता, अन्ये सर्वे अनुयायिनः। सर्वे सर्वे नेतारः सर्वे अनुयायिनः इति अत्र क्लिष्टकरं कार्यम्। अत्र आदिवासिजनानां कृते अमेरिकायाम् उच्यते, there is only one chief, everybody is an Indian इति उच्यते। नाम कस्मिंश्चित् अवसरे एकः एव अग्रणीः, परन्तु अनुयायिनः यदा नेतृत्वकौशलं प्राप्नुवन्ति अभावे कश्चित् अनुयायी तत्पदं स्वीकृत्य अग्रे अन्यान् नेतुं शक्नोति। वैशिष्ट्यम् अन्येषामपि नेतृत्वगुणप्राप्तिः। कः लाभः नाम, अथवा मर्मस्थानभङ्गः इति उच्यते। नाम सिंगल पॉइंट फेटल फेल्योर। हेतुः अभावे तस्य अस्वस्थः भवति। यथा वयसा अत्र वार्धक्येन विरामं स्वीकरोति, तत्र अन्ये जनाः तत्र सङ्घटनं नेतुं समर्थाः न सन्ति चेत् तत्र बहु कष्टाय भवति। यत्र कर्णधारः नौकायां तस्य हानिः भवति, तत्र जनाः तत्र किं कुर्वन्ति महासमुद्रे। कर्ण अन्य कश्चित् तत्र कैप्टन् पदवीं स्वीकृत्य अत्र नौकां चालयेत् इति एव। तदेव अत्र संस्थात् एवं न भवति। अहमेव प्रबन्धकः, अहमेव अग्रणी, अहमेव सर्वत्र, अहमेव यावदायुषम् अहमेव इति अन्यायं न तत्र प्रवर्तयति। तद् अत्र अस्य वैशिष्ट्यम् अस्ति। इत्येव कालिदासः वदति शाकुन्तले, सिद्ध्यन्ति कर्मसु महत्स्वपि यन्नियोज्याः सम्भावना गुणमवेहितमीश्वराणाम् किं वा विवेश्य दरुणस्तमसां विभेता तं चेत् सहस्रकरणो धुरीनाकृष्यत्। नियोज्याः महत्स्वपि कर्मसु सिद्ध्यन्ति। अनुयायिनः महत्स्वपि कर्मसु सिद्ध्यन्ति। कारणं किं? यद् ईश्वराणां स्वामिनां संभावना गुणं, प्रेरणा गुणम्, आदरभावः तम् अवैहि जानीहि न तु। तम् अत्र उदाहरणं वदति। तम् अरुणं सहस्रकरणः आदित्यः धुरीन अकरिष्यत् चेत्, आदौ अरुणः तत्र सारथिः आदौ धुरीन अस्ति चेत् कथं तत्र अरुणोदयः भवति? अरुणः तमसां विभेता अभविष्यत् किं वा इति। अत्र अरुणोदयः कथं भविष्यति इति अत्र उच्यते। तत्र तु अकरिष्यत् अभविष्यत् इति लिङ्लकारः। तत् विरलप्रयोगः वाङ्मये अपि
विरलेन प्रयुज्यते तद् ज्ञातव्यम् नाम रूट्स् फार् एम्प्लायी सक्सेस् एन्करेजस् दम् ट्रीट्स् दम् वित् आनर् अण्ड् पब्लिक् कमेण्डेशन् सङ्घटने सर्वदा प्रशंसां न कुर्मः परन्तु कदाचित् करणीयम् एव सर्वेषां पुरतः करणीयम् एव इति कालिदासवचनं सुन्दरम् अपि च सः विशेषज्ञैः समावृतः परिवेष्टितः समये शिक्षकैः सद्भिः साङ्गत्यरहितो नृपः शत्रुबाधा विहीनोऽपि स्वयमेव विनश्यति इति तिरुकुरळ् इति महान् ग्रन्थः शास्त्रग्रन्थः तस्य अनुवादः श्रीरामदेशिकवर्यैः कृतमस्ति तदेव अत्र उच्यते अवसरं शिक्षकैः नाम विशेषज्ञैः सद्भिः यः नृपः साङ्गत्यरहितः भवति तत्र शत्रुबाधा शत्रवः विरोधिनः नास्ति चेत् अपि स्वयमेव विनश्यति नेता स्वयं विशेषज्ञः प्रायः न स्यात् कदाचित् भवति कदाचित् न परन्तु सः शीघ्राध्यायी विशेषज्ञैः परिवेष्टितः समावृतः सराउण्डेड् बाय एक्स्पर्ट्स् नेता स्वबलं न्यूनताञ्च अवगच्छति अहं न सर्वज्ञः एतेषां साहाय्येन एव मम कार्यं प्रचलति इति ज्ञात्वा तान् पृच्छति समालोचकाः तु धीराः ते मन्त्रयन्ते यथा तथं निर्भयम् यद् भवता चिन्तितं तन्न साधु न प्रविशतु किन्तु अन्यः उपायः अस्ति तद् पश्यतु तत् सर्वान् विशेषज्ञैः सह समालोच्य साधु विचार्य सः यद्यपि स्व अभिप्रायः भिन्नः अस्ति चेदपि तेषाम् उपदेशं स्वीकृत्य सम्यक् पुनः पुनः समालोच्य निश्चिनोति तर्तु विमर्शने विप्रतिपत्त्यां सत्यां किं कार्यम् प्रतिपत्तिः अस्ति एव परन्तु सः यद् मया चिन्तितं तदेव साधु इति न चिन्तयति सः एव नेता अन्यथा यदा तिरुकुरळ् मध्ये उक्तं शत्रुबाधा विहीनोऽपि स्वयमेव विनश्यति अत्र विशेषज्ञः भवतु वा पादस्पर्शिनः दासाः भवतु वा डू यू नीड एक्सपर्ट्स आर साइकोफोन्स वयं भारते प्रत्यक्षं पश्यामः एकः नेता अस्ति तत्र रत्नैः विशेषज्ञैः समावृतः अन्यः साधुवादिनः यद् सर्वं तत्र विप्रतिपत्तिः अस्ति चेत् अभिप्रायभेदः अस्ति चेत् सः
निष्कासयति। अतः एव ते कार्यं कुर्वन्ति, तद् भवतु नाम। अपि च सः संशयग्राही विमृश्यकारी, संशयं गृह्णाति। सिद्धिसन्देहास्पदता इति जनार्दनमहोदय वदति। नाम इति उच्यते, द ग्रेटेस्ट् रिस्क इस् नाट् टेकिंग एनी रिस्क। तदर्थं महोदय वदति धीराः एव सिद्धिसन्देहास्पदता 50% स्यात् चेदपि कार्यस्य महत्त्वम् अवगत्य कार्ये प्रवर्तन्ते इति वदति। तत् सत्यम्। यदा विशेषज्ञैः समावृतः नेता सम्यक् विचिन्त्य कार्यस्य महत्त्वम् अवगत्य संशये सत्यपि अग्रे सरति, नयति, सः विघ्नैः पुनः पुनः जन्यमान चेदपि प्रारब्धात् न विरमति, प्रारब्धं न त्यजति। इदेव भर्तृवचनम् अस्ति। तत्तु केवलं अक्षिणी निमील्य अग्रे सरामि इति न, तद् पर्वतात् अधोपतनम् इति भवति। तत् सम्यक् विमृश्य कार्यस्य महत्त्वम् अवगत्य इति। सर्वदा फलसिद्धिः वा तदपि नास्ति, परन्तु आयत्यां गुणदोषज्ञः तदात्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञः विपदा नाभिभूयते। तत्तु सर्वम् अस्माकं शास्त्रेषु वाङ्मये भारतीयग्रन्थेषु सुभादिशेषु नेतृत्वगुणं सर्वत्र सम्यक् गुणः प्रतिपादितः। अत्र पाश्चात्यानां मैनेज्मेण्ट् इन्स्टिट्यूट् इति तत्र गत्वा ज्ञातुमिति आवश्यकं नास्ति। नाम अस्माकं संस्कृतौ सर्वम् अस्ति एव। अत्र अन्यः विषयः नियोज्यानाम् अर्हता ज्ञानम्। अनेन हेतुना कार्यमेतत् कर्तुमयं क्षमः इत्थमालोच्य तत्कार्ये स एव प्रेर्यतां नृपैः। अनेन हेतुना कार्यमेतत् अयं कर्तुं क्षमः इति ज्ञात्वा आलोच्य तत्कार्ये सः एव प्रेर्यतां नृपैः। नेता एषः एतस्मिन् विषये निपुणः इति ज्ञात्वा कार्ये प्रवर्तयति इति अत्र उक्तमस्ति। अत्र नियोज्याः, अत्र मम जीवने एवं दृष्टं, नियोज्याः चतुर्विधाः। अत्र उत्तमः अस्ति, उत्तमकल्पः अस्ति, मध्यमः अस्ति, अधमः अस्ति। उत्तमः कः? सः अनुक्त्वा कार्यं करोति, संशयं गृह्णाति, यथा आवश्यकं स्वामिनम्। अत्र यजमानम् इति पदं मास्तु। यजमानं नाम सोमपि इति यज्ञदीक्षितः, तदा हि तत्र व्यवहारे तद् मास्तु। स्वामिनं वा ईश्वरं वा इति वक्तव्यं। यथा आवश्यकम् उपगच्छति, आसन्ने महासंशये एव सूचयति, निवारणमपि यथामति। एवमस्ति महोदय, अत्र महासंशयः एवं
कर्तुं शक्नुमः खलु इति अपि यथामति उदयिष्यति, अन्यान् प्रेरयति, प्रशिक्षयति, प्राप्तविश्वासः, कार्यसाधनक्षमः, नेतृत्वगुणशीलः, प्रशिक्षणशीलः, गणकार्यशीलः, वरिष्ठपदवीं प्राप्तुम् अर्हः इति अस्ति। अत्र सः उपरि गच्छति, सः एव अनुयायी प्रशिक्षितः नेता भवति, तदेव बहवः उत्तमाः नियोज्याः भवेयुः सङ्घटने। उत्तमकल्पः नाम ईषद्न्यूनः, ईषदेव सः न्यूनः उत्तमनियोज्यस्य अपेक्षया। अत्र कर्तव्यं कार्यपद्धतिं च जानाति सः, परन्तु सूचयित्वा कार्ये प्रविशति, संशये उत्पन्ने पृच्छति, स्वाध्यायी, प्राप्तविश्वासः, प्रशिक्षणेन अग्रे सर्तुम् अर्हः। सः अपि शीघ्रमेव कालक्रमेण उत्तमनियोज्यः भवति। मध्यमः अपि अस्ति, सः तु अनुभवसिद्धः नास्ति। जनः इति न, मध्यमः उपरि गन्तुम् अर्हः प्रायः, कार्ये समर्थप्रायः, स्वामिनः मार्गदर्शनम् आवश्यकं, पर्यवेक्षणेन कार्यं करोति, कर्तव्यमत् कार्यप्रणालिका इति बोधनीयं, पर्यवेक्षणम् आवश्यकं, कालक्रमेण अग्रे सर्तुं योग्यप्रायः। अधमः नियोज्यः निष्कासनीयः, सः तु अलसः, उक्त्वा अपि न कार्यं करोति इति। योज्यानां गुणवत्तानुगुणं कार्ये नेता प्रवर्तयति, तदा हि एव झटिति तद् ज्ञातव्यम्। अपि च आफलोदयकर्म, आफलोदयम् अथवा रघूणाम् अन्वयमुक्षे इति कालिदासः यदा वदति तत्र तेषां गुणवत्ता दूषते। आफलोदयम्, आफलसिद्धेः इति मल्लिनाथः आपलोदयमिति अव्ययीभावः, आफलोदयात् इति विग्रहवाक्यम्। आपलसिद्धेः कर्म यस्य सः, कर्माणौ कर्मणां सः कार्यसाधनक्षमः, प्रारब्धात् न विरमति उक्तम्। सर्वदा फलसिद्धिः भवति वा? न भवेत्। कार्येषु प्रवृत्तः प्रायः पञ्चषु एकः वा, एकं वा द्वे वा एव तत्र फलसिद्धिः, फलेग्रही भवति, परन्तु तदुत्तु तेन सह भग्नाशेन भवति। स्थिरप्रतिज्ञः, यथा प्रतिज्ञां स्वीकृतवान् तत् स्थैर्यम् अस्ति। प्रयासः पुनः पुनः पराभवे नाम पराजये, भग्नाशे च सत्यपि, तदा नूतनोपायेन साधयितुं प्रयतते। तत्र अक्षिगोचरे एव लक्ष्यं सर्वदा अस्ति, एकाग्रचित्तः। Always a basketball player, always his eye on the ball. एतत्तु सम्यक् सर्वैः ज्ञातव्यम्, आचरणीयं। I encourage my team members to try hard and hard, make mistakes and fail. I know they will succeed after several failed attempts. इति इलान् महोदय अस्ति। पुनः पुनः पराभवे सति जयप्राप्तिः भवति एव इति सः वदति। तत्तु सत्यं। मयापि
एवं संघटने नेतृत्वकौशलम् इति विषये यथामति उक्तं भवन्तः कार्यकर्तारः सर्वे शैलीं प्राप्नुवन्तु इति परमेश्वरं सम्प्रार्थ्य सर्वान् प्रणिपत्य उपसंहरामि। सवित्रीभिर्वाजां शशिमणिशिलाभङ्गरुचिभिः वैशिन्याद्याभिः त्वां सगजननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिः वाग्देवी वदन कमलामोदमधुरैः। अन्तिमे अत्र भारतस्य नेता प्रधानमन्त्री नरेन्द्र मोदी वर्यस्य विषये स्वानुभवं कथयति। विदेशमन्त्री जयशंकर महोदयः तस्य यूट्यूब प्रदर्शनं लघु प्रदर्शनम् अस्ति, भवन्तः सर्वे शृण्वन्तु। तस्य नेतृत्वकौशलं कथम् अस्ति इति बिन्दुः एव प्रदर्श्यते इति उक्त्वा पुनः च विरमामि। हर। I've been here last 2 days in the company of very close friends, interesting people. And one question which always people ask me, Acha, what is it like traveling? Maine traveling not kya dekha, but everybody hears, अरे वो सोते नहीं हैं, 4 घंटे सोते हैं, it must be very tough. So I actually make a reference to it in my book, saying that Prime Minister Modi has been as demanding of the Indian system. I actually did not have courage to write, and of his ministers. So, demanding of the Indian system, as he has been unsparing of himself. His visits abroad are legendary for his punishing schedule. And the one which, to my mind, ranks toughest was a 5-day trip. We started in the morning, we went to Afghanistan. We reached Qatar that day, spent one night, did our job in Qatar. Next day we were on the plane, रात को plane में बिताया. Went to Switzerland, did our job, got on a plane, spent another night on a plane, went to United States, spent 1 day there, went from there to Mexico the next day, got on a plane, spent 1 more night on a plane, and came back to India. So it was a 5-day trip to 5 countries, 3 nights on a plane. And these habits even today continue. So the last trip which we just did, हम लोग आपने देखा होगा, we were in Japan. So we arrived in Japan, again 1 night on a plane, 1 night on the ground, next night on a plane back. Total ground time 40 hours. इसमें से आप 4 घंटे नींद के लिए निकाल लीजिए, 36 hours. 23 meetings in 36 hours. And I will tell you the icing on this. We arrive in the morning, flying all night, and there is a cabinet meeting as soon as we arrive. So this is what Prime Minister Modi
नटेश महोदयः भिन्नेषु गोष्ठीषु मेलनेषु वा कार्यकर्तॄन् बोधयति एव, किन्तु सम्प्रति ईषदनारोग्ये सत्यपि समयं स्वीकृत्य सर्वेभ्यः लाभदायकम् इदं भाषणं दत्तवान् इति महान् सन्तोषः। सङ्घटनं नाम किं, नेता को वा भवेत्, अस्माकं काव्यैः ग्रन्थैः च सुष्ठु निरूपितानि लक्षणानि महोदयः उपस्थापितवान् अद्य। अन्ते मोदीवर्यस्य कार्यशैल्याः उत्तमेन उदाहरणेन समापितवान् च। एतेन भाषणेन वयं सर्वेपि कार्यकर्तारः प्रेरणां प्राप्य इतोपि सम्यक्तया संस्कृतभारत्याः कार्यम् अग्रे नेतुम् अर्हामः इति नास्ति संशयः। महोदयाय हार्दं कार्तज्ञं निवेदयामि। सर्वेभ्यः वीक्षकेभ्यः श्रोतृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण कार्यक्रममिमं समाप्तिं नयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।